अग्निर्मे वाचिश्रितः अग्निर्मे वाचिश्रितः अग्निर्मे वाचिश्रितः अग्निर्मे वाचिश्रितः अग्निर्मे वाचिश्रितः अग्निर्मे वाचिश्रितः वाग्धृदये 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 अग्निर्मे वाचिश्रितः अग्निर्मे वाचिश्रितः वाग्धृदये वाग्धृदये अग्निर्मे वाचिश्रितः अग्निर्मे वाचिश्रितः वाग्धृदये वाग्धृदये हृदयं मयि हृदयं मयि हृदयं मयि हृदयं मयि हृदयं मयि हृदयं मयि अहममृते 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 अमृतं ब्रह्मणि अमृतं ब्रह्मणि अमृतं ब्रह्मणि अमृतं ब्रह्मणि अमृतं ब्रह्मणि अमृतं ब्रह्मणि हृदयं मयि हृदयं मयि अहममृते अहममृते अमृतं ब्रह्मणि अमृतं ब्रह्मणि हृदयं मयि हृदयं मयि अहममृते अहममृते अमृतं ब्रह्मणि अमृतं ब्रह्मणि अग्निर्मे वाचिश्रितः अग्निर्मे वाचिश्रितः वाग्धृदये वाग्धृदये हृदयं मयि हृदयं मयि अहममृते अहममृते अमृतं ब्रह्मणि अमृतं ब्रह्मणि अग्निर्मे वाचिश्रितः वाग्धृदये हृदयं मयि अहममृते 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 अमृतं ब्रह्मणि वायुर्मे प्राणे श्रितः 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 प्राणो हृदये प्राणो हृदये प्राणो हृदये प्राणो हृदये प्राणो हृदये प्राणो हृदये हृदयं मयि हृदयं मयि अहममृते अहममृते अमृतं ब्रह्मणि अमृतं ब्रह्मणि
वायुर्मे प्राणेश्रितः वायुर्मे प्राणेश्रितः प्राणो हृदये प्राणो हृदये हृदयं मयि हृदयं मयि अहममृते अहममृते अमृतं ब्रह्मणि अमृतं ब्रह्मणि वायुर्मे प्राणेश्रितः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि वायुर्मे प्राणेश्रितः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि वायुर्मे प्राणेश्रितः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि वायुर्मे प्राणेश्रितः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि वायुर्मे प्राणेश्रितः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि अग्निर्मे वाचिश्रितः वाग्हृदये वायुर्मे प्राणेश्रितः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि अग्निर्मे वाचिश्रितः वाग्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि वायुर्मे प्राणेश्रितः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि अग्निर्मे वाचिश्रितः वाग्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि वायुर्मे प्राणेश्रितः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि अग्निर्मे वाचिश्रितः वाग्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि वायुर्मे प्राणेश्रितः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रितः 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 चक्षुर्हृदये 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 सूर्यो मे चक्षुषि श्रितः सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये चक्षुर्हृदये हृदयं मयि हृदयं मयि अहममृते अहममृते अमृतं ब्रह्मणि अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रितः सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये चक्षुर्हृदये हृदयं मयि हृदयं मयि अहममृते अहममृते अमृतं ब्रह्मणि अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अहममृते
अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि स्थितः चन्द्रमा मे मनसि श्रितः चन्द्रमा मे मनसि स्थितः चन्द्रमा मे मनसि श्रितः चन्द्रमा मे मनसि स्थितः चन्द्रमा मे मनसि श्रितः मनोहृदये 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 चन्द्रमा मे मनसि स्थितः चन्द्रमा मे मनसि श्रितः मनोहृदये मनोहृदये हृदयं मयि हृदयं मयि अहममृते अहममृते अमृतं ब्रह्मणि अमृतं ब्रह्मणि चन्द्रमा मे मनसि स्थितः चन्द्रमा मे मनसि श्रितः मनोहृदये मनोहृदये हृदयं मयि हृदयं मयि अहममृते अहममृते अमृतं ब्रह्मणि अमृतं ब्रह्मणि चन्द्रमा मे मनसि स्थितः मनोहृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि स्थितः मनोहृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि स्थितः मनोहृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि स्थितः मनोहृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि श्रितः मनोहृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि स्थितः मनोहृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि स्थितः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि श्रितः मनोहृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि स्थितः मनोहृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि
सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि श्रितः मनोहृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रिताः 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 श्रोत्रगुं हृदये श्रोत्रगुं हृदये श्रोत्रगुं हृदये श्रोत्रगुं हृदये श्रोत्रगुं हृदये श्रोत्रगुं हृदये दिशो मे श्रोत्रे श्रिताः दिशो मे श्रोत्रे श्रिताः श्रोत्रगुं हृदये श्रोत्रगुं हृदये हृदयं मयि हृदयं मयि अहममृते अहममृते अमृतं ब्रह्मणि अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रिताः दिशो मे श्रोत्रे श्रिताः श्रोत्रगुं हृदये श्रोत्रगुं हृदये हृदयं मयि हृदयं मयि अहममृते अहममृते अमृतं ब्रह्मणि अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रिताः श्रोत्रगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रिताः श्रोत्रगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रिताः श्रोत्रगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रिताः श्रोत्रगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रिताः श्रोत्रगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रिताः श्रोत्रगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे रेतसि श्रिताः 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 रेतो हृदये रेतो हृदये रेतो हृदये रेतो हृदये रेतो हृदये रेतो हृदये आपो मे रेतसि श्रिताः आपो मे रेतसि श्रिताः रेतो हृदये रेतो हृदये हृदयं मयि हृदयं मयि अहममृते अहममृते अमृतं ब्रह्मणि अमृतं
ब्रह्मणि आपो मे रेतसि श्रिताः आपो मे रेतसि श्रिताः रेतो हृदये रेतो हृदये हृदयं मयि हृदयं मयि अहममृते अहममृते अमृतं ब्रह्मणि अमृतं ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे स्थिताः श्रोत्रगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रिताः श्रोत्रगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रिताः श्रोत्रगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि अग्निर्वेवाचिश्रितः वाग्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि वायुर्मे प्राणे श्रितः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि श्रितः मनो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे स्थिताः श्रोत्रगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि अग्निर्मे वा
वाचश्रितः वाग्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि वायुर्मे प्राणे श्रितः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि श्रितः मनो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रिताः श्रोत्रगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि अग्निर्मे वाचिश्रितः वाग्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि वायुर्मे प्राणे श्रितः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि श्रितः मनो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रिताः श्रोत्रगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि